निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारी तिलकशनकैस्तृत्यत इव चिरं ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्तेम्नो भवतु कुशलं शैलतनये कुचौ सद्यः स्विद्यत्तटघटितकूर्पासभिरुरौ कशन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिधानद्दं देवी त्रिवलिलवली वल्लिभिरिवा गुरुत्वं विस्तारं क्षितिधरपति पार्वती निजात् नितम्बादाच्छिद्या त्वयि हरणरूपेण निददे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्ब प्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवती सुवृत्ताभ्यां पत्युः प्रणतिकटिनाभ्यां गिरिसुते विदिग्ने जानुभ्यां विबुधकरिकुम्भद्वयमसि।